श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। चतुर्विंशः सर्गः। चतुर्विंशः सर्गः। राक्षसी निर्भर्त्सनम्। राक्षसी निर्भर्त्सनम्। ततः सीतां समस्तास्ता। ततः सीतां समस्तास्ता। राक्षस्यो विकृताननाः। राक्षस्यो विकृताननाः। ततः सीतां समस्तास्ता। ततः सीतां समस्तास्ता। राक्षस्यो विकृताननाः। राक्षस्यो विकृताननाः। परुषं परुषानार्य। परुषं परुषानार्य। ऊचुस्तां वाक्यमप्रियम्। ऊचुस्तां वाक्यमप्रियम्। परुषं परुषानार्य। परुषं परुषानार्य। ऊचुस्तां वाक्यमप्रियम्। ऊचुस्तां वाक्यमप्रियम्। ततः सीतां समस्तास्ता राक्षस्यो विकृताननाः। परुषं परुषानार्य ऊचुस्तां वाक्यमप्रियम्। किं त्वमन्तः पुरे सीते। किं त्वमन्तः पुरे सीते। सर्वभूतमनोहरे। सर्वभूतमनोहरे। किं त्वमन्तः पुरे सीते। किं त्वमन्तः पुरे सीते। सर्वभूतमनोहरे। सर्वभूतमनोहरे। महार्हशयनोपेते। महार्हशयनोपेते। न वासमनुमन्यसे। न वासमनुमन्यसे। महार्हशयनोपेते। महार्हशयनोपेते। न वासमनुमन्यसे। न वासमनुमन्यसे। किं त्वमन्तः पुरे सीते। सर्वभूतमनोहरे। महार्हशयनोपेते। न वासमनुमन्यसे। मानुषी मानुषस्यैव। मानुषी मानुषस्यैव। भार्या त्वं बहुमन्यसे। भार्या त्वं बहुमन्यसे। मानुषी मानुषस्यैव। मानुषी मानुषस्यैव। भार्या त्वं बहुमन्यसे। भार्या त्वं बहुमन्यसे। प्रत्याहर मनोरामात्। प्रत्याहर मनोरामात्। न त्वं जातु भविष्यसि। न त्वं जातु भविष्यसि। प्रत्याहर मनोरामात्। प्रत्याहर मनोरामात्। न त्वं जातु भविष्यसि। न त्वं जातु भविष्यसि। मानुषी मानुषस्यैव भार्या त्वं बहुमन्यसे। प्रत्याहर मनोरामात्। न त्वं जातु भविष्यसि। त्रैलोक्यवसुभोक्तारम्। त्रैलोक्यवसुभोक्तारम्। रावणं राक्षसेश्वरम्। रावणं राक्षसेश्वरम्। त्रैलोक्यवसुभोक्तारम्। त्रैलोक्यवसुभोक्तारम्। रावणं राक्षसेश्वरम्। रावणं राक्षसेश्वरम्। भर्तारमुपसंगम्य। भर्तारमुपसंगम्य। विहरस्व यथा सुखम्। विहरस्व यथा सुखम्। भर्तारमुपसंगम्य। भर्तारमुपसंगम्य। विहरस्व यथा सुखम्। विहरस्व यथा सुखम्। त्रैलोक्यवसुभोक्तारम् रावणं राक्षसेश्वरम् भर्तारमुपसंगम्य विहरस्व यथा सुखम्। मानुषी मानुषं तं तु। मानुषी मानुषं तं तु। राममिच्छसि शोभने। राममिच्छसि शोभने। मानुषी मानुषं तं तु। मानुषी मानुषं तं तु। राममिच्छसि शोभने। राममिच्छसि शोभने। राज्याद्भ्रष्टमसिद्धार्थम्। राज्याद्भ्रष्टमसिद्धार्थम्। मया दृष्टमसिद्धार्थम्। विक्लवं त्वमनिन्दिते। विक्लवं त्वमनिन्दिते। राज्याद्भ्रष्टमसिद्धार्थम्। राज्याद्भ्रष्टमसिद्धार्थम्। विक्लवं त्वमनिन्दिते। विक्लवं त्वमनिन्दिते। मानुषी मानुषं तं तु राममिच्छसि शोभने। राज्याद्भ्रष्टमसिद्धार्थम् विक्लवं त्वमनिन्दिते। राक्षसीनां वचः श्रुत्वा। राक्षसीनां वचः श्रुत्वा। सीता पद्मनिभेक्षणा। सीता पद्मनिभेक्षणा। राक्षसीनां वचः श्रुत्वा। राक्षसीनां वचः श्रुत्वा। सीता पद्मनिभेक्षणा। सीता पद्मनिभेक्षणा। नेत्राभ्याम् अश्रुपूर्णाभ्याम्। नेत्राभ्याम् अश्रुपूर्णाभ्याम्। इदं वचनमब्रवीत्। इदं वचनमब्रवीत्। नेत्राभ्याम् अश्रुपूर्णाभ्याम्। नेत्राभ्याम् अश्रुपूर्णाभ्याम्। इदं वचनमब्रवीत्। इदं वचनमब्रवीत्। राक्षसीनां वचः श्रुत्वा सीता पद्मनिभेक्षणा। नेत्राभ्याम् अश्रुपूर्णाभ्याम् इदं वचनमब्रवीत्। यदिदं लोकविद्विष्टम्। यदिदं लोकविद्विष्टम्। उदाहरत सङ्गताः। उदाहरत सङ्गताः। यदिदं लोकविद्विष्टम्। यदिदं लोकविद्विष्टम्। उदाहरत सङ्गताः। उदाहरत सङ्गताः। नैतन्मनसि वाक्यं मे। नैतन्मनसि वाक्यं मे। किल्बिषं प्रतिभाति वः। किल्बिषं प्रतिभाति वः। नैतन्मनसि वाक्यं मे। नैतन्मनसि वाक्यं मे। किल्बिषं प्रतिभाति वः। किल्बिषं प्रतिभाति वः। यदिदं लोकविद्विष्टम् उदाहरत सङ्गताः। नैतन्मनसि वाक्यं मे किल्बिषं प्रतिभाति वः। न मानुषी राक्षसस्य। न मानुषी राक्षसस्य। भार्या भवितुमर्हति। भार्या भवितुमर्हति। न मानुषी राक्षसस्य। न मानुषी राक्षसस्य। भार्या भवितुमर्हति। भार्या भवितुमर्हति। कामं खादत मां सर्वाः। कामं खादत मां सर्वाः। न करिष्यामि वो वचः। न करिष्यामि वो वचः। कामं खादत मां सर्वाः। कामं खादत मां सर्वाः। न करिष्यामि वो वचः। न करिष्यामि वो वचः। न मानुषी राक्षसस्य भार्या भवितुमर्हति। कामं खादत मां सर्वाः। न करिष्यामि वो वचः। दीनो वा राज्यहीनो वा। दीनो वा राज्यहीनो वा। यो मे भर्ता स मे गुरुः। यो मे भर्ता स मे गुरुः। दीनो वा राज्यहीनो वा। दीनो वा राज्यहीनो वा। यो मे भर्ता स मे गुरुः। यो मे भर्ता स मे गुरुः। तं नित्यमनुरक्तास्मि। तं नित्यमनुरक्तास्मि। यथा सूर्यं सुवर्चला। यथा सूर्यं सुवर्चला। तं नित्यमनुरक्तास्मि। तं नित्यमनुरक्तास्मि। यथा सूर्यं सुवर्चला। यथा सूर्यं सुवर्चला। दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः। तं नित्यमनुरक्तास्मि यथा सूर्यं सुवर्चला। यथा शची महाभाग। यथा शची महाभाग। शक्रं समुपतिष्ठति। शक्रं समुपतिष्ठति। यथा शची महाभाग। यथा शची महाभाग। शक्रं समुपतिष्ठति। शक्रं समुपतिष्ठति। अरुन्धती वसिष्ठं च। अरुन्धती वसिष्ठं च। रोहिणी शशिनं यथा। रोहिणी शशिनं यथा। अरुन्धती वसिष्ठं च। अरुन्धती वसिष्ठं च। रोहिणी शशिनं यथा। रोहिणी शशिनं यथा। यथा शची महाभागा। शक्रं समुपतिष्ठति। अरुन्धती वसिष्ठं च रोहिणी शशिनं यथा। लोपामुद्रा यथागस्त्यं। लोपामुद्रा यथागस्त्यं। सुकन्या च वनं यथा। सुकन्या च वनं यथा। लोपामुद्रा यथागस्त्यं। लोपामुद्रा यथागस्त्यं। सुकन्या च वनं यथा। सुकन्या च वनं यथा। सावित्री सत्यवन्तं च। सावित्री सत्यवन्तं च। कपिलं श्रीमती यथा। कपिलं श्रीमती यथा। सावित्री सत्यवन्तं च। सावित्री सत्यवन्तं च। कपिलं श्रीमती यथा। कपिलं श्रीमती यथा। लोपामुद्रा यथागस्त्यं सुकन्या च वनं यथा। सावित्री सत्यवन्तं च कपिलं श्रीमती यथा। सौदासं मदयन्तीव। सौदासं मदयन्तीव। केशिनी सगरं यथा। केशिनी सगरं यथा। सौदासं मदयन्तीव। सौदासं मदयन्तीव। केशिनी सगरं यथा। केशिनी सगरं यथा। नैषधं दमयन्तीव। नैषधं दमयन्तीव। हैमी पतिमनुव्रता। वैमी पतिमनुव्रता। नैषधं धमयन्तीव। नैषधं दमयन्तीव। हैमी पतिमनुव्रता। वैमी पतिमनुव्रता। सौदासं मदयन्तीव। केशिनी सगरं यथा। नैषधं दमयन्तीव। वैमी पतिमनुव्रता। तथाहमिक्ष्वाकुवरं। तथाहमिक्ष्वाकुवरं। रामं पतिमनुव्रता। रामं पतिमनुव्रता। तथाहमिक्ष्वाकुवरं। तथाहमिक्ष्वाकुवरं। रामं पतिमनुव्रता। रामं पतिमनुव्रता। सीताया वचनं श्रुत्वा। सीताया वचनं श्रुत्वा। राक्षस्य क्रोधमूर्छिताः। राक्षस्य क्रोधमूर्छिताः। सीताया वचनं श्रुत्वा। सीताया वचनं श्रुत्वा। राक्षस्य क्रोधमूर्छिताः। राक्षस्य क्रोधमूर्छिताः। तथाहमिक्ष्वाकुवरं रामं पतिमनुव्रता। सीताया वचनं श्रुत्वा राक्षस्य क्रोधमूर्छिताः। भर्त्स्ययन्ति स्म परुषैः। भर्त्सयन्ति स्म परुषैः। वाक्यैरावणचोदिताः। वाक्यैरावणचोदिताः। भर्त्स्ययन्ति स्म परुषैः। भर्त्सयन्ति स्म परुषैः। वाक्यैरावणचोदिताः। वाक्यैरावणचोदिताः। अवलीनः स निर्वाक्यः। अवलीनः स निर्वाक्यः। हनूमान् शिंशुपाद्रुमे। हनूमान् शिंशुपाद्रुमे। अवलीनः स निर्वाक्यः। अवलीनः स निर्वाक्यः। हनूमान् शिंशुपाद्रुमे। हनूमान् शिंशुपाद्रुमे। भर्त्सयन्ति स्म परुषैः वाक्यैरावणचोदिताः। अवलीनः स निर्वाक्यः हनूमान् शिंशुपाद्रुमे। सीतां सन्तर्जयन्ती सा। सीतां सन्तर्जयन्ती सा। राक्षसीरशृणोत्कपिः। राक्षसीरशृणोत्कपिः। सीतां सन्तर्जयन्ती सा। सीतां सन्तर्जयन्ती सा। राक्षसीरशृणोत्कपिः। राक्षसीरशृणोत्कपिः। तामभिक्रम्य संक्रुद्धा। तामभिक्रम्य संक्रुद्धा। वेपमानां समन्ततः। वेपमानां समन्ततः। तामभिक्रम्य संक्रुद्धा। तामभिक्रम्य संक्रुद्धा। वेपमानां समन्ततः। वेपमानां समन्ततः। सीतां सन्तर्जयन्ती सा राक्षसी अशृणोत् कविः। तामतिक्रम्य संक्रुद्धा वेपमानां समन्ततः। भृशं संलिलुहुर्दीप्तान् भृशं संलिलुहुर्दीप्तान् प्रलम्बान् दशनच्छदान्। प्रलम्बान् दशनच्छदान्। भृशं संलिलुहुर्दीप्तान् भृशं संलिलुहुर्दीप्तान् प्रलम्बान् दशनच्छदान्। प्रलम्बान् दशनच्छदान्। ऊचुश्च परमक्रुद्धाः ऊचुश्च परमक्रुद्धाः प्रगृह्याशु परश्वधान्। प्रगृह्याशु परश्वधान्। ऊचुश्च परमक्रुद्धाः ऊचुश्च परमक्रुद्धाः प्रगृह्याशु परश्वधान्। प्रगृह्याशु परश्वधान्। वृषं संलिलुहुर्दीप्तान् प्रलम्बान् दशनच्छदान्। ऊचुश्च परमक्रुद्धाः प्रगृह्याशु परश्वधान्। नेयमर्हति भर्तारम् नेयमर्हति भर्तारम् रावणं राक्षसाधिपम्। रावणं राक्षसाधिपम्। नेयमर्हति भर्तारम् नेयमर्हति भर्तारम् रावणं राक्षसाधिपम्। रावणं राक्षसाधिपम्। संभत्स्यमाना भीमाभिः संवत्स्यमाना भीमाभिः राक्षसीभिर्वरानना। राक्षसीभिर्वरानना। संभर्स्यमाना भीमाभिः संवत्स्यमाना भीमाभिः राक्षसीभिर्वरानना। राक्षसीभिर्वरानना। नेयमर्हति भर्तारम् रावणं राक्षसाधिपम्। संवत्स्यमाना भीमाभिः राक्षसीभिर्वरानना। सा बाष्पम् अपमार्जन्ती सा बाष्पम् अपमार्जन्ती शिंशपां तामुपागमत्। शिंशपां तामुपागमत्। सा बाष्पम् अपमार्जन्ती सा बाष्पम् अपमार्जन्ती शिंशपां तामुपागमत्। शिंशपां तामुपागमत्। ततस्तां शिंशपां सीता ततस्तां शिंशपां सीता राक्षसीभिः समावृता। राक्षसीभिः समावृता। ततस्तां शिंशपां सीता ततस्तां शिंशपां सीता राक्षसीभिः समावृता। राक्षसीभिः समावृता। सा बाष्पम् अपमार्जन्ती शिंशपां तामुपागमत्। ततस्तां शिंशपां सीता राक्षसीभिः समावृता। अभिगम्य विशालाक्षी अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता। तस्थौ शोकपरिप्लुता। अभिगम्य विशालाक्षी अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता। तस्थौ शोकपरिप्लुता। तां कृशां दीनवदनां तां कृशां दीनवदनां मलिनाम्बरधारिणीं मलिनाम्बरधारिणीं तां कृशां दीनवदनां तां कृशां दीनवदनां मलिनाम्बरधारिणीं मलिनाम्बरधारिणीम्। अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता। तां कृशां दीनवदनां मलिनाम्बरधारिणीम्। भत्सयां चक्रिरे सीतां वत्सयां चक्रिरे सीतां राक्षस्यस्तां समन्ततः। राक्षस्यस्तां समन्ततः। भत्सयां चक्रिरे सीतां वत्सयां चक्रिरे सीतां राक्षस्यस्तां समन्ततः। राक्षस्यस्तां समन्ततः। ततस्तां विनता नाम ततस्तां विनता नाम राक्षसी भीमदर्शना। राक्षसी भीमदर्शना। ततस्तां विनता नाम ततस्तां विनता नाम राक्षसी भीमदर्शना। राक्षसी भीमदर्शना। वत्सयां चक्रिरे सीतां राक्षस्यस्तां समन्ततः। ततस्तां विनता नाम राक्षसी भीमदर्शना। अब्रवीत् कुपिताकारा। अब्रवीत् कुपिताकारा। कराला निर्नतोदरी। कराला निर्नतोदरी। अब्रवीत् कुपिताकारा। अब्रवीत् कुपिताकारा। कराला निर्नतोदरी। कराला निर्नतोदरी। सीते पर्याप्तमेतावद्। सीते पर्याप्तमेतावद्। भर्तुः स्नेहो निदर्शितः। भर्तुः स्नेहो निदर्शितः। सीते पर्याप्तमेतावद्। सीते पर्याप्तमेतावद्। भर्तुः स्नेहो निदर्शितः। भर्तुः स्नेहो निदर्शितः। अब्रवीत् कुपिताकारा कराला निर्नतोदरी। सीते पर्याप्तमेतावद् भर्तुः स्नेहो निदर्शितः। सर्वत्रातिकृतं भद्रे। सर्वत्रातिकृतं भद्रे। व्यसनायोपकल्पते। व्यसनायोपकल्पते। सर्वत्रातिकृतं भद्रे। सर्वत्रातिकृतं भद्रे। व्यसनायोपकल्पते। व्यसनायोपकल्पते। परितुष्टास्मि भद्रं ते। परितुष्टास्मि भद्रं ते। मानुषस्ते कृतो विधिः। मानुषस्ते कृतो विधिः। परितुष्टास्मि भद्रं ते। परितुष्टास्मि भद्रं ते। मानुषस्ते कृतो विधिः। मानुषस्ते कृतो विधिः। सर्वत्रातिकृतं भद्रे व्यसनायोपकल्पते। परितुष्टास्मि भद्रं ते मानुषस्ते कृतो विधिः। ममापि तु वचः पथ्यं। ममापि तु वचः पथ्यं। ब्रुवन्त्या कुरु मैथिली। ब्रुवन्त्या कुरु मैथिली। ममापि तु वचः पथ्यं। ममापि तु वचः पथ्यं। ब्रुवन्त्या कुरु मैथिली। ब्रुवन्त्या कुरु मैथिली। रावणं भज भर्तारं। रावणं भज भर्तारं। भर्तारं सर्वरक्षसां। भर्तारं सर्वरक्षसां। रावणं भज भर्तारं। रावणं भज भर्तारं। भर्तारं सर्वरक्षसां। भर्तारं सर्वरक्षसां। ममापि तु वचः पथ्यं ब्रुवन्त्या कुरु मैथिली। रावणं भज भर्तारं भर्तारं सर्वरक्षसां। विक्रान्तं रूपवन्तं च। विक्रान्तं रूपवन्तं च। सुरेशमिव वासवम्। सुरेशमिव वासवम्। विक्रान्तं रूपवन्तं च। विक्रान्तं रूपवन्तं च। सुरेशमिव वासवम्। सुरेशमिव वासवम्। दक्षिणं त्यागशीलं च। दक्षिणं त्यागशीलं च। सर्वस्य प्रियदर्शनम्। सर्वस्य प्रियदर्शनम्। दक्षिणं त्यागशीलं च। दक्षिणं त्यागशीलं च। सर्वस्य प्रियदर्शनम्। सर्वस्य प्रियदर्शनम्। विक्रान्तं रूपवन्तं च सुरेशमिव वासवम्। दक्षिणं त्यागशीलं च सर्वस्य प्रियदर्शनम्। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।